महागणाधिपतये नमः। महासरस्वत्यै नमः। श्रीविष्णुरूपाय नमः शिवाय। वागर्धाविव संपृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीक्रोधिनाम संवत्सरमु दक्षिणाजनमु शरदृतु कार्तीकमासमु कृष्णपक्षमु అష్టమి స్థిరవాసరము। ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న యావన్ మందికి, ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న యావన్ మందికి వేదమాత యొక్క ఆశీస్సులు, అనేక శుభాభివందనములు। ఆశీర్వచనం। ఓం శతం జీవ శరదో వర్ధమాన ఇత్యపినికమో భవతి శతమితి శతం దీర్ఘమాజరమరుతజేనావర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః। ఆజుర్దా అగ్నే హవిషో జుషాణో ఘృత ప్రతీకో ఘృతయో నిరేధి घृतं पीत्वा बधुचारगविजं पितेव पुत्रमभिरक्षताधिमम्। ॐ अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति सोमयास्ते मयो भुव ऊतयः सन्ति दाशुषे ताभिर्नाभिता भवा अग्निर्मूर्धा भुवः त्वन्नः सोमजाते धामानि तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अचित्ते यच्च गृमादेव्ये जने देनैर्दक्षैः प्रभूते पूरुषत्पदा देवेषु च सवितर्मानुषेषु च त्वन्नो अत्र सुवतादनागसः चोदयित्रे सूनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती पावीरवि कन्या चित्रायुः सरस्वती वीरपत्नी धियं धातु ग्नाभिरच्छिद्रगुं शरणगुं सजोषादुराधर्षं गृणते शर्मयगुं सतो पूषागा अन्वेतु नः पूषा रक्षत्वर्वतः पूषावाजगुं सनोतु नः शुक्रं ते अन्यद्यजतं ते अन्यद्विषुरूपे अहने ज्यौरिवासी विश्वाहिमाया अवसस्वधावो भद्राते पूषन्निहरातिरस्तु ते वर्धन्तस्वतवसो महित्वनानाकन्तस्थिहृदिचक्रिरे सदः विष्टर्यद्धावद्वृषणं मदच्युतं वयो न सीदं नधिपतिः शिप्रिये प्रचित्रमर्कं गृणते तु राजमारुताय स्वदवसे भरद्भम् ये सहागुंसि सहसा सहन्ते रेजते अग्ने पृथिवी मखेभ्यः विश्वे देवाः द्यावानः पृथिवी इमगुं सिद्धमद्यदि विस्पृशम् यज्ञं देवेषु यच्छताम् प्रभोर्वजे पितरा नव्यसेभिर्गेर्भिः कृणध्वगुं सदने अर्तस्य आनोऽद्या वा पृथिवी दैव्येन जनेन जातं महिवां वधूथम् अग्निगुस्तोमेन बोधय समिधानो अमर्त्यम् हव्या देवेषु नो दधतु सहव्यवाडमर्त्य उषिग्दूतश्च लोहितः अग्निर्धिया समृण्वति शन्नो भवन्तु वाजे वाजे शतमानं भवति शतायुः पुरुषः शतेन्द्रियः
आयुष्येवेन्द्रिये प्रतिष्ठते। ॐ वृषशैलाधिप एव दैवतन्नः वृषभाद्रेश्वर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् श्रीवेङ्कट एव दैवतन्नः श्री श्रीनिवास परदैवतन्नः श्री श्रीनिवास परमन्धनन्नः श्री श्रीनिवास कुलदैवतन्नः श्री श्रीनिवास परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मी करतर कमले सर्वदा दानलक्ष्मी दोर्दंडे वीरलक्ष्मी हृदय सरसिजे भूतकारुण्यलक्ष्मी खड्गाग्रे शौर्यलक्ष्मी निखिल गुणगणाडंबरे कीर्तिलक्ष्मी सर्वांगे सौम्यलक्ष्मी मयतु विजयतां सर्वसाम्राज्यलक्ष्मी श्रियकान्ताय कल्याण निधये निधयेत्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।